महिम्नः पारन्ते परम विदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथा वाचः सर्वस्वमति परिणामावधिगृणन् ममाप्येष स्तोत्रे हर निरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयो रतद्व्यावृत्यायञ्च कितमभिधत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविध गुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममृतम् निर्मितवत् तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथन पुण्येन भवता पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता तव ईश्वर्यं यत्तज्जगदुदय रक्षा प्रलयकृत् त्रयी वस्तु व्यस्तन्ति सृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयाम रमणिम् विहन्तुम् व्याक्रोशिम् विदधत इहैके जडधियः किमीह किं कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादानैति च अतर्क्यैश्वर्ये त्वय्यनवसरदुस्थो हतधियः कुतर्कोऽयं कांश्चिन्मुखरयति मोहाय जगतः अजन्मानो लोकाः किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्याद्भुवन जनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवर संशेरतैमे त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्यादृजुकुटिलनापथजुषान् नृणामेको गम्यस्त्वमसि पयसामर्णवैव महोक्षखट्वाङ्गम् परशुरजिनम् भस्मफणिनः कपालम् चेत्ति यत्तव वरदतन्त्रोपकरणम् सुरास्तान्ताम् वृद्धिम् ददति तु भवद्ब्रूप्रणिहितान् न हि स्वात्मा रामौ विषयमृगतृष्णा भ्रमयति ध्रुवम् कश्चित् सर्वम् सकलमपरस्त्वध्रुवमिदम् परोद्रव्याद्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मितैव स्तुवन् जिह्रेमि त्वान्न खलु ननु दृष्टा मुखरता तव ऐश्वर्यं यत्नाद्यदुपरि विरिञ्चिर्हरिरधः परिच्छेत्तुं यात्ता वनलमनलस्कन्दवपुषः ततो भक्तिश्रद्धा भरगुरुगृणद्भ्याङ्गिरिशय स्वयन्तस्थेताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमवैरव्यतिकरन् दशास्यो यद्बाहूनभृतरणकण्डूपरवशान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्ते स्त्रिपुरहर विस्फूर्जितमिदम् अमुष्टत्वत्सेवा समधिगतसारम् भुजवनम् पलात्कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्या पाताले प्यलशचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासि ध्रुवमुपचितो मुह्यति खलः यद्रुद्धिं सुत्राम्णो वरद परमोच्चैरपि सतीम् अधश्चक्रे बाणः परिजन विधेयस्त्रिभुवनः
न तच्चित्रं तस्मिन् वरिवसि तरि त्वच्चरणयोर् न कस्याप्युन्नत्यै भवति शिरसस्त्वयि अवनतिः अकाण्ड ब्रह्माण्ड क्षयचकित देवासुरकृपा विधेयस्यासीद्य स्त्रिनयन विषं संहृतवतः सकल्माशकण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवन भयभङ्गौ व्यसनिनः असिद्धार्थानैव क्वचिदपि स देवासुरनरे निवर्तन्ते नित्यै जगति जैनो यस्य विशिखाः स पश्यन्नीशत्वावितरसुरसाधारणमभूत् स्मर स्मर्तव्यात्मा न हि वशिशुपथ्यः परिभवः महीपादाघातात् व्रजति सहसा संशयपदम् पदम् विष्णोर्भ्राम्यद्भुज परिगरुग्णग्रहगणम् मुहुर्द्यौर्दौस्थैयात्यनिभृत जटा ताडित तटा जगद्रक्षायै त्वन्नटसि ननु वामैव विभुता वियद्व्यापी तारागणगुणित फेनोद्गमरुचि प्रवाहो वाराय पृषत लघु दृष्ट शिरसि ते जगद्वीपाकारै जलधि वलयन्ते न कृतमे यनेनैवोन्नेयन् धृतमहिम दिव्यं तव वपुः रथः क्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिशर इति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधि विधेयैः क्रीडन्त्यो न खलु परतन्त्राः प्रभुदियः हरिस्ते साहस्रं कमलबलिमाधाय पदयोर्यदेकोने तस्मिन्निजमुदहरन्नेत्रकमलम् गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगताम् क्रतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमताम् क्व कर्म प्रध्वस्तम् फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवम् श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्म सुजनः क्रियादक्षो दक्ष क्रतुपतिरधीशस्तनुवृताम् ऋषीणामार्त्विज्यौ शरणदसदस्याः सुरगणाः क्रतुभ्रेशस्त्वत्तः क्रतुफलविधानौ व्यसनिनो ध्रुवं कर्तुश्रद्धा विधुरमभिचाराय हिमखाः प्रजानाथन्नाथ प्रसभमविकं स्वान् दुहितरम् गतं रोहिद्भूतांरिरमैषु मृष्यस्य वपुषा धनुष्पाणेर्यातन् दिवमपि सपत्रा कृतममुन् प्रसन्तं तेद्यापि त्यजति न मृगौ व्याधरभसः स्वलावण्या शंसा धृतधनुषमहन्नाय तृणवत् पुरः प्लुष्टं दृष्ट्वा पुरमथन पुष्पायुधमपि यदि स्त्रैणं देवी यमनिरत देहार्धघटनात् अवैति त्वामद्धावत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहरपिशाचा सहचराश् चिता भस्मालेपस्रगपि नृकरोटि परिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलम् तथापि स्मर्तृणां वरद परमं मङ्गलमसि मनः प्रत्यक्चित्ते सविधमवधायात्तमरुतः
प्ररुष्यद्रो मानः प्रमदसलिलोत्सङ्गितदृशः यदा लोक्यालादौ हृदैव निमज्जामृतमये दधत्यन्तस्तत्त्वम् किमपि यमिनस्तत् किल भवान् त्वमर्कस्त्वम् सोमस्त्वमसि पवनस्त्वम् हुतवः त्वमापस्त्वम् व्योम त्वमुदरनिरात्मा त्वमिति च परिच्छिन्नामेवम् त्वयि परिणता बिभ्रतु गिरन् न विद्मस्तत्तत्त्वम् वयमिह तु यत्त्वन्न भवसि त्रयीन् तिस्रो वृत्तिस्त्रिभुवनमथो त्रीनपि सुरान् अकाराद्यैर्वर्णैस्त्रिभिरभिदधत्तीर्ण विकृति तुरीयन्ते धामध्वनिभिरवरुन्धानमणुभिः तमस्तं व्यस्तं त्वं शरणदगृणात्योमिति पदम् भवः शर्वो रुद्रः पशुपतिरथोऽग्रः सह महान् तथा भीमेशानाविति यदभिधानाष्टकमिदम् अमुष्मिन् प्रत्येकम् प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रणिहित नमस्योऽस्मि भवते नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमो नमः क्षोधिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति शर्वाय च नमः बहलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तौ मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृश परिणति चेत क्लेशवशं क्वचेदं क्वच तव गुणसीमो लङ्घिनी शश्वदृद्धिः इति चकितममन्दी कृत्यमां भक्तिराधाद् वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमौ स्यात् कज्जलौ सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमुर्वी लिखति यदि गृहीत्वा शारदा सर्वकालन् तदपि तव गुणाना मीशपारन्न याति असुरसुरमुनीन्द्रैर्रर्चितस्येन्दुमौलेर्ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठ पुष्पदन्ताभिधानो रुचिरमलघुवृत्तैः स्तोत्रमेतच्चकार अहरहर न वद्यन् धूर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च दीक्षादानन्तपस्तीर्थम् ज्ञानम् यागादिकाः क्रियाः महिम्नस्तव पाठस्य कलान्नार्हन्ति षोडशीम् आसमाप्तमिदं स्तोत्रम् पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारि शिवमीश्वरवर्णनम् महेशान्नापरो देवो
महिम्नो नापरा स्तुतिः अघोरा नापरो मन्त्रो नास्ति तत्त्वं गुरोः परम् कुसुमदशन नामा सर्वगन्धर्वराजः शिशुशशिधरमौलेर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षीत् दिव्य दिव्यम् महिम्नः सुरवर मुनि पूज्यम् स्वर्गमोक्षैकहेतुम् पठति यदि मनुष्य प्राञ्जलिर्नान्यचेताः व्रजति शिव समीपम् किन्नरैः स्तूयमानः स्तवनमिदममोघम् पुष्पदन्त प्रणीतम् श्रीपुष्पदन्त मुख पङ्कज निर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेश प्रीयतां मे सदाशिवः यदक्षरं पदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर हरि ओं पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्ति। महिम्नः पारन्ते परमविदुषो यद्यसदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथा वाचः सर्वस्वमतिपरिणामावधिगृणन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयो रतद्व्यावृत्यायं च कितमभिधत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममृतं निर्मितवत् तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथन पुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता तव ईश्वर्यं यत्तज्जगदुदय रक्षा प्रलयकृत् त्रयी वस्तु व्यस्तन्ति सृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणिम् विहन्तुं व्याक्रोशिं विदधतैहैके जडधियः किमीह किङ्कायः स खलु किमुपायस्त्रिभुवनम् किमा